जोयाङ्गर्वन्दरश्रीभ्यां पत्नीषु विवर्ति अपागुणसेन वरुणो न साम्नेन्द्रगुं श्रियै जनयन्नप्सुराजा। आद्य ओम सुखरूप प्रबोधज्ञ। हाथ में पुष्प ले लो, जल है, हाँ जल दे दो बेटा, जल दे दो। ओम पवित्रेतो वैष्णव्यौ सविदुर्वः प्रसुदुनाम्य श्रेण पवित्रेण सूर्यशरश्मिः तस्य ते पवित्रपदे पवित्रभूतसि यद्गामः पुनीत च गेयम्। ओम पुनन्तु मा देव जनाः पुनन्तु मनसा धियः पुनन्तु विश्वाभूतानि जातवेदः पुनीहि मा। आचमन कान पकड़ लो। ओम नारायणाय नमः स्वाहा नारायणं वोपनाथु माधवाय नमः स्वाहा माधवं वोपनाथु केशवाय नमः स्वाहा केशवं वो पुनातु। हस्तो प्रक्षाल्य गोविंदाय नमः गोविंदं वो पुनातु। सभी लोग भगवान गणेश का स्मरण करें। ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। स्वपादपद्मप्रणतः भक्तकल्याणकारिणे लिकुठाराय गणाधिपतये नमः। एकदन्ताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओम गंगणपतये नमो नमः। बोल गणपति भगवान की। क्योंकि सभी कार्यों का कुशल संपादन भगवान गणेश जी के बगैर नहीं हो सकता। विघ्न विनाशक हैं तो वो भगवान गणेश जी सदा सहाय बने रहे तो ये कार्य संभव है। बुद्धि लो जी, ये भागवत जी को खोल दो। ओम लो भाई। ओम सरस्वती ज्योतिरंगरमन्दरश्रीभ्यां पत्नीस्मृतिं विपद्य वागुणसेन वरुणं साम्नेन्द्रगुं श्रियै जनयन्नप्सुराजा सरस्वत्यै नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणिं च समर्पयामि। गन्धाक्षतपुष्पाणिं च समर्पयामि, कुसुमपुष्पमालां च समर्पयामि, धूपमाघ्रापयामि, दीपं च दर्शयामि, नैवेद्यं निवेदयामि, ताम्बूलं भुजफलं ऋतुफलं दक्षिणाद्रव्यं च समर्पयामि। ओम श्रीमद्भागवत महापुराणाय नमः। पुरुषो पुराण पुरुषोत्तमाय नमो नमः। द्रव्य दक्षिणान्ते नमस्करोमि नमः। श्रुवितार्थाय जगदाधारे हितवे साष्टाङ्गोऽयं प्रणामस्ति प्रयत्नेन मया कृतः। बोल श्रीमद्भागवत भगवान की। अब सभी लोग।